नमो विष्णुपादाय रूपानुगप्रियाय च श्रीमते भक्ति दयित माधव स्वामी नामिने। सत सज्जन वंदित पाद जुगम जुगधर्म प्रचारक धूर्ज जनम जनताश शुभाशन शक्तिधरम प्रणमामि च माधव देव पदम प्रणमामि च माधव देव पदम प्रणमामि च माधव देव पदम्। अतिदीर्घ मनोहर गौरतनुं मृदुमन्द सुहासयुतास्य धरम् उरुलम्बितहस्तशुरूपयुतं प्रणमामि च माधव देव पदं प्रणमामि च माधव देव पदं प्रणमामि च माधव देव पदम्। शिशुकालशुपाभ्यशु यत्नपरं जननी सविधे श्रुतशास्त्रमतं परमा।